शोकदन्ताय विद्महे उग्ररूपाय धीमहि तन्नो राहुः प्रचोदयात्। अस्य श्रीराहुकवचमहामन्त्रस्य चन्द्रऋषिः अलट्टच्छन्दः राहुर्देवता हां बीजं ह्रीं शक्तिः हूं कीलकम् मम राहुग्रहप्रसादसिद्ध्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं सत्त्वाकारं किरीटिनं सैंहिकेयं कराळास्यं भक्तानामभयप्रदं राहुं चतुर्भुजं चर्म शूलखड्गवराङ्कितं कृष्णमाल्याम्बरधरं कृष्णगन्धानुलेपनं गोमेधकविभूषं च विचित्रमकुटान्वितं कृष्णसिंहरथं वेरुं यान्तं चैवाप्रदक्षिणम् नीलाम्बरशिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुश्रोत्रमर्धशरीरवान् नासिके मे कराळास्य शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनः कण्ठं मे कष्टनाशनः भुजङ्गेशो भुजौ पातु नीलमाल्यः करौ मम पातु वक्षस्तमो मूर्तिः पातु नाभिं विधुं मुदः कटिं मे विकटः पातु चोरु मे सुरपूजितः स्वर्भानुर्जानुमी पातु जङ्घे मे पातु चाप्यगुः गुल्फो ग्रहाधिपः पातु नीलचन्दनभूषितः पादो नीलाम्बरः पादो सर्वाङ्गं सिंहिकासुतः राहोरिदं कवचमीप्सितवस्तुतं यो भक्त्या पठेदनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलाञ्च श्रियः समृद्धिम् आरोग्यमाशु विजयाद्यसुरप्रसादात्।